क्लैब्यम् मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप। ओम श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता दशमोऽध्यायः दशमोऽध्यायः विभूतियोगः। विभूतियोगः। श्रीभगवानुवाच श्रीभगवानुवाच भूय एव महाबाहो भूय एव महाबाहो शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः न मे विदुः सुरगणाः प्रभवन्न महर्षयः प्रभवन्न महर्षयः। अहमादिर्हि देवानाम् अहमादिर्हि देवानां महर्षीणां च सर्वशः महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः न मे विदुः सुरगणाः प्रभवन्न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च यो मामजमनादिं च वेत्ति लोकमहेश्वरम् वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते।
प्रमुच्यते यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो सुखं दुःखं भवो भावो भयं च भयमेव च भयं च भयमेव च बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च सुखं दुःखं भवो भावो भयं च भयमेव च बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः अहिंसा समता तुष्टिः तपोदानै यशो यशः तपोदानै यशो यशः भवन्ति भावा भूतानां भवन्ति भावा भूतानां मत्त एव पृथग्विधाः मत्त एव पृथग्विधाः अहिंसा समता तुष्टिस्तपोदानै यशो यशः अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा चत्वारो मनवस्तथा मद्भावा मानसा जाता मद्भावा मानसा जाता येषा लोक इमाः प्रजाः येषाल्लोक इमाः प्रजाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषा लोक इमाः प्रजाः मद्भावा मानसा जाता येषाल्लोक इमाः प्रजाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषा लोक इमाः प्रजाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषाल्लोक इमाः प्रजाः एतां विभूति योगञ्च एतां विभूति योगञ्च मम यो वेत्ति तत्त्वतः
मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन सोऽविकम्पेन योगेन युज्यते नात्र संशयः युज्यते नात्र संशयः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः एतां विभूति योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः सोऽविकम्पेन योगेन युज्यते नात्र संशयः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः एतां विभूति योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् इति मत्वा भजन्ते माम् बुधा भावसमन्विताः बुधा भावसमन्विताः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः इति मत्वा भजन्ते मां बुधा भावसमन्विताः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् बोधयन्तः परस्परम् कथयन्तश्च मान् नित्यम् कथयन्तश्च मान् नित्यम् तुष्यन्ति च रमन्ति च तुष्यन्ति च रमन्ति च मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् कथयन्तश्च मान् नित्यम् तुष्यन्ति च रमन्ति च कथयन्तश्च मान् नित्यम् तुष्यन्ति च रमन्ति च मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् कथयन्तश्च मान् नित्यम् तुष्यन्ति च रमन्ति च मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् कथयन्तश्च मान् नित्यम् तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगन्तम् ददामि बुद्धियोगन्तम् येन मामुपयान्ति ते येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगन्तं येन मामुपयान्ति ते ददामि बुद्धियोगन्तं येन मामुपयान्ति ते
अथ 10मोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तम् येन मामुपयान्ति ते।